మీకు బెస్ట్ మ్యాచ్ దొరకాలంటే వెంటనే పెళ్లి యాప్‌ని డౌన్‌లోడ్ చేసుకోండి. పెళ్లి యాప్‌ని డౌన్‌లోడ్ చేసుకుంటే పెళ్లి గ్యారంటీ. आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति। आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुर्गणाः लोकपाला सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि
नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्रीसुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति। आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्रीसुब्रह्मण्य
रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकम् निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनम् कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्रीसुब्रह्मण्यस्तोत्रम् सम्पूर्णम् फलमु ज्ञानप्राप्ति मोक्षप्राप्ति आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकम् निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनम् कर्तुमुद्यम्य रूपाणि
भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति। आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकम् पञ्चकं दुःखजनकम् पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति।
आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकम् निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम् फलमु ज्ञानप्राप्ति मोक्षप्राप्ति आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्त
श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति। आदित्य विष्णु विघ्नेश रुद्रब्रह्ममरुर्गणाः लोकपालाः सर्वदेवाश्चराचरमिदं जगत् सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम् एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः एवमज्ञानगाढान्ध तमसोपहत चेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे विष्णुवादनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया सर्वान् कामान् अवाप्नोति भवदाराधनात् खलु मम पूजामनुग्रह्य सुप्रसन्नो भवानघ चपलं मन्मथवशम् अमर्यादमसूयकं पञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः इति श्री सुब्रह्मण्यस्तोत्रम् सम्पूर्णम्। फलमु ज्ञानप्राप्ति मोक्षप्राप्ति।
प्राप्ति